सर्वेभ्यो नमो नमः। अहमद्य एकां कथां श्रावयामि। इयं कथा महाभारते वनपर्वणि तृतीयाध्याये वर्णिता वर्तते। पाण्डवानां वनवासस्य आरम्भकालः अस्ति। यदा पाण्डवाः वनं प्रति गच्छन्तः आसन् तदा केचन तपस्विनः ब्राह्मणाः अपि तैः सह अरण्यं गन्तुं निश्चयं कृतवन्तः। धर्मराजः युधिष्ठिरः तेषां ब्राह्मणानां भावं ज्ञात्वा यद्यपि प्रसन्नः अभवत्, किन्तु तस्य मनसि एका गभीरा चिन्ता समुत्पन्ना। एतेषां तपस्विनां ब्राह्मणानां भोजनस्य व्यवस्था कथं करणीया? ब्राह्मणाः युधिष्ठिरस्य चिन्तां ज्ञात्वा अवदन्, हे राजन्, भवान् अस्माकं विषये मा करोतु चिन्ताम्। वयम् अरण्ये उपलब्धानि फलानि खादित्वा तृप्तिं यास्यामः। परन्तु धर्मनिष्ठः युधिष्ठिरः तेन उत्तरेण तुष्टिं न अलभत। अतिथीनां सेवा मम धर्म इति भावनया प्रेरितः युधिष्ठिरः पुरोहितस्य आचार्यस्य धौम्यस्य निकटं गत्वा स्वानुजानां सन्निधौ एवम् उक्तवान्, परित्यक्तुं न शक्तोऽस्मि, दानशक्तिश्च नास्ति मे, कथमत्र मया कार्यं तद्ब्रूहि भगवन् मम। ततः आचार्यः धौम्यः किञ्चित् ध्यात्वा विचार्य च अवदत्, हे राजन्, चिन्तां मा कुरु, अस्याः समस्यायाः समाधानं वर्तते। भगवतः सूर्यस्य प्रकाशात् एव पृथिव्याम् अन्नस्य उत्पत्तिर्भवति। अतः अन्नस्य स्वामी भगवान् सूर्यः वर्तते। त्वं तस्य भगवतः 800 पवित्रनामानि जप्त्वा श्रद्धया उपासनां कुरु। धौम्यऋषेः उपदेशानुसारं युधिष्ठिरः कठोरं व्रतम् आस्थाय सूर्यदेवस्य आराधनाम् आरब्धवान्। विधिपूर्वकम् 800 नामानि जप्त्वा सः अनवरतं तपः अकरोत्। युधिष्ठिरस्य तपसा भगवान् सूर्यः तस्य सम्मुखं प्रकटीभूतः। युधिष्ठिरः तस्मै भगवते श्रद्धया प्रणामान् समर्पितवान्। तदा भगवान् सूर्यः प्रसन्नः सन् अहमन्नं प्रदास्यामि 7 च ते समाः इति अवदत्। अर्थात, हे युधिष्ठिर, तुभ्यमहं 12 वर्षपर्यन्तम् अन्नं दास्यामि। भगवान् सूर्यः युधिष्ठिराय ताम्रनिर्मितम् एकम् अद्भुतं पात्रं प्रदत्तवान्, अक्षयपात्रम्। तस्य पात्रस्य वैशिष्ट्यम् आसीत् यत् तस्मिन् पात्रे निर्मितं स्वल्पमपि भोजनं बहुभिः अतिथिभिः खादितेपि न समाप्तिं गच्छति स्म। सर्वेभ्यः भोजनं कारयित्वा अन्ते यदा द्रौपदी स्वयं भोजनं करोति तदा एव तद्भोजनं समाप्तिं गच्छति स्म। एतादृशम् अद्भुतं वरं प्राप्य युधिष्ठिरः अत्यन्तं प्रमुदितः अभवत्। सः आचार्यस्य धौम्यस्य चरणयोः प्रणामं कृत्वा कृतज्ञतां निवेदितवान्। यदा वनवासेऽपि ब्राह्मणानां तपस्विनां च सेवा सुलभा जाता तदा युधिष्ठिरस्य चिन्तापि अपगता। ततश्च प्रतिदिनं द्रौपदी तस्मिन् अक्षयपात्रे भोजनं पचति। ततः युधिष्ठिरः प्रथमं ब्राह्मणेभ्यो भोजनं कारयति, अनन्तरं स्वानुजेभ्यः भोजनं कारयति, तदनन्तरम् एव स्वयं भोजनं करोति, अन्ते द्रौपदी भोजनं करोति। यदा द्रौपदी भोजनं करोति स्म तदा भोजनं समाप्तिं गच्छति स्म। एवं सूर्यदेवस्य कृपया प्राप्तम् अक्षयपात्रं पाण्डवानां वनवासकालेऽपि धर्मे, सेवायां, सत्कारे च स्थिरतां सम्पादयितुं साहाय्यं कृतवत्। यतः सर्वं युधिष्ठिरस्य श्रद्धायाः, विश्वासस्य, तपसः च परिणामः आसीत्।